ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಇವತ್ತು ಮಾಘ ಶುಕ್ಲ ಪ್ರದೋಷ ಈ ಪ್ರದೋಷವು ಶುಕ್ರವಾರದ ದಿನ ಬಂದಿರೋದ್ರಿಂದ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿದ್ರೆ ತುಂಬಾ ಅಧಿಕ ಫಲ ತುಂಬಾ ಬೇಗ ಸಿಕ್ತದೆ ಇದು ಶಿವಶಕ್ತಿ ಬೀಜ ಮಂತ್ರ ಮತ್ತು ಈ ಮಂತ್ರ ಅಷ್ಟು ಸುಲಭವಾಗಿ ಸಿಗುವುದಿಲ್ಲ ಈ ಮಂತ್ರವನ್ನು ಎಂದು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ತಲಾ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದ್ರೆ ತುಂಬಾ ಸಮಯದಿಂದ ಇದ್ದ ದುರ್ಗತಿ ನಾಶವಾಗುತ್ತದೆ ಸಮಸ್ತ ಪಾಪಗಳು ನಾಶವಾಗಿ ಹೋಗುತ್ತವೆ ಹಣಕಾಸಿನ ಸಮಸ್ಯೆಗಳು ದೂರವಾಗುತ್ತವೆ ವ್ಯಾಪಾರ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಸಾಲಬಾಧೆಯಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಮತ್ತು ಶಿವಶಕ್ತಿಯರ ಅಸೀಮಿತ ಕೃಪೆ ದೊರೆಯುತ್ತದೆ ಇವತ್ತು ಸಂಜೆ ಐದು ಹದಿನೈದರಿಂದ ಆರು ನಲವತ್ತ ಐದರ ಮಧ್ಯದ ಸಮಯದಲ್ಲಿ ಅಶ್ವತ್ಥ ವೃಕ್ಷದ ಕೆಳಗಡೆ ಒಂದು ತುಪ್ಪದ ದೀಪ ಹಚ್ಚಿ ನಂತರ ಐದು ಪ್ರದಕ್ಷಿಣೆಯನ್ನು ಹಾಕಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ಬನ್ನಿ ಈ ರೀತಿ ಮಾಡಿದರೆ ಮನೆಗೆ ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿ ಬರುತ್ತಾರೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಜಯಾ ಏಕಾದಶಿಯು ಯಾವ ಪಕ್ಷದಲ್ಲಿ ಬರುತ್ತದೆ ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಬಿ ಶುಕ್ಲ ಪಕ್ಷದಲ್ಲಿ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಗಾಯತ್ರಿ ದೇವಿ ಗಾಯತ್ರಿ ದೇವಿಯವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಇದು ಮಾಘ ಮಾಸದ ಎಷ್ಟನೇ ಪ್ರದೋಷ ಎ ಒಂದನೇ ಪ್ರದೋಷ ಬಿ ಎರಡನೇ ಪ್ರದೋಷ ಸಿ ಮೂರನೇ ಪ್ರದೋಷ ಡಿ ನಾಲ್ಕನೇ ಪ್ರದೋಷ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶಿವಶಕ್ತಿ ಬೀಜ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಶಿವಶಕ್ತಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवषक्षतये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवषक्षतये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशाय नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम सर्वदुर्गतिनाशायनाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्तये मम नाशाय फट् ॐ श्रीं ह्रीं क्लीं शं शिवशक्ये मम नाशाय फट्